ವೀಕ್ಷಕರಿಗೆ ನಮಸ್ಕಾರ ಸುಬ್ರಹ್ಮಣ್ಯ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿ ಇದು ಸು ಪುತ್ರ ಲಾಭಕ್ಕಾಗಿ ಅಥವಾ ಮಕ್ಕಳ ಒಂದು ಪರೀಕ್ಷೆಗಾಗಿ ಸರ್ಪದೋಷ ನಿವಾರಣೆಗೆ ಹಾಗಾಗಿ ಈ ಸುಬ್ರಹ್ಮಣ್ಯ ಅಷ್ಟೋತ್ತರವನ್ನು ಹೇಳ್ಕೊಳ್ಳಿ ಓಂ ಸ್ಕಂದಾಯ ನಮಃ ಓಂ ಗುಹಾಯ ನಮಃ ಓಂ ಷಣ್ಮುಖಾಯ ನಮಃ ॐ फालनेत्रसुताय नमः ॐ प्रभवे नमः ॐ पिङ्गलाय नमः ॐ कृत्तिकासूनवे नमः ॐ शिकिवाहनाय नमः ॐ द्विषड्भुजाय नमः ॐ द्विषण्णेत्राय नमः ॐ शक्तिधराय नमः ओम पिशिताश प्रभंजनाय नम ओं तारकाहिणे नम ओं रक्षोबलमर्दनाय नमः ओम मत्ताय नमः ओम प्रमत्ताय नमः ओम उन्मत्ताय ओम सुरसैन्य सुरक्षकाय नमः ओम देवसेनापतये नमः य नमः ॐ कृपालवे नमः ॐ भक्तवत्सलाय नमः ॐ उमासुताय नमः ॐ शक्तिधराय नमः ॐ कुमाराय नमः ॐ क्रौञ्चधारणाय नमः ॐ सेनान्ये नमः ॐ अग्निजन्मने नमः ॐ विशाखाय नमः ॐ शङ्करात्मजाय नमः ॐ शैवाय नमः ॐ स्वामिने नमः ॐ गणस्वामिने नमः ॐ सर्वस्वामिने नमः ॐ सनातनाय नमः ॐ अनन्तशक्तये नमः ॐ अक्षोभ्याय नमः ओम पार्वती ियनंदनाय नम ओं गंगा सुतायूता नम ओं अहुताय नम ओं पावकात्म नम ओं जृंभाय नम ओं प्रजृंभाय नम ओं उजृंभाय नम ओं कमलासन संस्तुताय नम ॐ एकवर्णाय नमः ॐ द्विवर्णाय नमः ॐ त्रिवर्णाय नमः ॐ सुमनोहराय नमः ॐ चतुर्वर्णाय नमः ॐ पञ्चवर्णाय नमः ॐ प्रजापतये नमः ॐ अहर्पतये नमः ॐ अग्निगर्भाय नमः ॐ शमीगर्भाय नमः ॐ विश्वरेतसे नमः ॐ सुरारिग्ने नमः ॐ हरिद्वर्णाय नमः ॐ शुभाकराय नमः ॐ वटवे नमः ॐ वटुवेषधृते नमः ॐ पूष्णे नमः ॐ गभस्तये नमः ॐ गहनाय नमः ॐ चन्द्रवर्णाय नमः ॐ कलाधराय नमः ॐ मायाधराय नमः ॐ महामायिने नमः ॐ कैवल्याय नमः ॐ शङ्करात्मजाय नमः ॐ विश्वयोनये नमः ॐ अमेयात्मने नमः ॐ तेजोनिधये नमः ॐ अनामयाय नमः ॐ परमेष्टिने नमः ॐ परब्रह्मणे नमः ॐ वेदगर्भाय नमः ॐ विराट्सुताय नमः ॐ पुलिन्दकन्याभर्त्रे नमः ॐ महासारस्वतावृताय नमः ॐ आश्रिताकिलदात्रे नमः ॐ चोरग्नाय नमः ॐ रोगनाशनाय नमः ॐ अनन्तमूर्तये नमः ॐ आनन्दाय नमः ॐ शिखण्ढीकृतकेतनाय नमः ॐ ढम्भाय नमः ॐ परमढम्भाय नमः ॐ महाडम्भाय नमः ॐ वृषाकपये नमः ॐ कारणोत्पत्तिदेहाय नमः ॐ कारणातीतविग्रहाय नमः ॐ अनीश्वराय नमः ॐ अमृताय नमः ॐ प्राणाय नमः ॐ प्राणाय प्राणायमरपरायणाय नमः ॐ विरुद्धहन्त्रे नमः ॐ वीरग्नाय नमः ॐ रक्तशामङ्गलाय नमः ॐ कुष्ठहारिणे नमः ॐ भुजङ्गोषाय नमः ॐ पुण्यदात्रे नमः ॐ श्रुतिप्रीताय नमः ॐ सुब्रह्मण्याय नमः ॐ गुहप्रियाय नमः ॐ ब्रह्मण्याय नमः